यासि श्रुतं हनुमत् परं यन्त्रमन्त्रादिकं सर्व त्वन्मुखोदीरितमया दया कुरु मयि प्राणनात् वेदितमुत्साहेत् कवचं वायुपुत्रस्य एकादश मुखात्मन इत्येवं वचनं श्रुत्वा प्रियाया प्रस्यान्वितं वक्तु प्र च क्रमे तत्र लोपामुद्रापति प्रभु अगच्छमस्कृत्वा रामदूतं हनुमन्तमहामतिं ब्रह्म सुन्दरी सादरं सनन्दनाय सुमहत चतुराणान् पासितं कवचं कामदं दिव्यं सर्वो रक्षो निर्वाहनं सर्वसम्पत्प्रदं पूण्यं मृत्यानां मधुरस्वरे विनियोग ॐ अस्य श्री मदेकादशमुख हनुमत्कवचस्य सनन्दनऋषिः अष्टुपचन्द प्रसन्नात्मा हनुमानदेवता वायुपुत्रेति ते मुख्यप्राणशक्ति सर्वकामात् जपे विनियोग ओम सफ्रेम बीज शक्ति धुक पातु शिरो मे पवनात्मज क्रोम बीजात्म नो पात मांद्रेस्वर क्षम बीज रूपी कर्णों में सीताशोक विनाशन ग्लोम बीजवाच्यो नाशा लक्ष्मण प्राणदायक वम बीजाथ कंठ पातु च अक्षय कारक एं बीजावाच्यो रज पात मे कपीनायक वम बीजकिित पा बाहू मे चंजनीसुताबीजो राक्ष दर्फा पाऊ च उदर रोम बीजमयो मद पा लंका विदा हर बीजधरो मात गुह्य देंद्र दे वंदी रंबीजात्मा सदा पातु चोरो सुग्रीव सचिव पातु जानूनी मे मनोजव पादो पादतले पा द्रोणाचलधरोहरी आदमस्तक पादू महाबल पूर्वे वानो मम आया कृत दक्षिणे नारसिंहस्तु नैरुत्याणनायक वारुनिशी मैं खगवक्त्रो हरीश्वर वायव्या भैरवमुख कौबेर्या पातु मां सदा क्रोडास्य पातु मां नित्यं ईशान्य रुद्रफदुक उद्वहयाननः पातु त्वदशेषमुखस्तथा रामास्य पातु सर्वत्र सौम्यरूपी महाभुज इत्येवं रामदूतस्य कवचं प्रपटेत सदा फलश्रुति एकादश मुख से तो मैया रक्षोदन कामदम सौम्यम सर्वसंपदी विधायकम् पुत्रदम धनदम च उग्रशत्रु संग विमदनम स्वर्गापवर्गदं दिव्यं चिन्तितात्प्रदं सुभम् एतत् कवचम् अज्ञात्वा मन्त्रसिद्धि न जायते चत्वारि शतसहस्राणि पठे क्षुदात्मना नर एकवार पठेन नित्यं कवचं सिदिदपुमान् द्विवार् वा त्रिवार् वा पठन आयुष्यमानुष्यात् क्रमेकादशादेवमावतन जपात् सुधि वर्षाते दर्शन साक्षा लभते नात्र संशय यम यम च चथ तम प्राप्नोति पुरुषः ब्रह्मोदीत मेंदी तवाग्रे कथित महता इत्येवम् मुक्त वचन महर्षि तृष्णि बभुवेन्दुमुखी निरीक्ष सहस्रचेता ही तदा तदीयो पादो नाना माति मुदा स्वभातु